श्रीगणेशाय नमः श्रीगुरुभ्यो नमः श्रीमात्रे नमः श्रीश्यामलाकवचम् श्रीदेव्युवाचा साधु साधु महादेव कथयस्वमहेश्वरा ये येन सम्पद्विधानेन साधकानां जयप्रदं विना जपं विना होमं विना मन्त्रं विना नुतिं यस्य स्मरणमात्रेण साधको धरणीपतिः श्रीभैरव उवाच शृणुदेवी प्रवक्ष्यामि मातङ्गीकवचं परं गोपनीयं प्रयत्नेन मौनेन जप माचरेत् मातङ्गीकवचं दिव्यं सर्वरक्षाकरं नृणां कवित्वं च महत्त्वं च गजवाजिसुतादयः शुभदं सुखदं नित्यमणिमादिप्रदायकं ब्रह्मविष्णुमहेशानां तेषामाद्या महेश्वरी श्लोकार्धं श्लोकमेकं वा यस्तु सम्यक् पठेन्नरः तस्य हस्ते सदैवास्ते राज्यलक्ष्मीर्नसंशयः साधकश्यामलां ध्यायिन् कमलासनसंस्थितः योनिमुद्रां करे बद्ध्वा शक्तिध्यानपरायणः कवचन्तु पटेद्यस्तु तस्य सुसर्वसम्पदः पुत्रपौत्रादिसम्पत्तिरन्ते मुक्तिश्च शाश्वती ब्रह्मरन्ध्रं सदा पायाच्छ्यामला मन्त्रनायिका ललाटं रक्षतां नित्यं कदम्बेशी सदा मम भ्रुवोपायच्च सुमुखी अव्यान नेत्रे च वैणिकी वीणावती नासिकां च मुखं रक्षतु मन्त्रिणी सङ्गीतयोगिनी दन्तान् अव्यादोष्ठौ शुकप्रिया चुबुकं पातु मेष्याम जिह्वां महेश्वरी कर्णो देवीस्तनो काली पातु कात्यायनीमुखम् नीपप्रिया सदा रक्षेदुदरं मम सर्वदा प्रियं करीप्रियव्यापी नाभिं रक्षतु मुद्रिणी स्कन्धौ रक्षतु सर्वाणि भुजो मे पातु मोहिनी कटिं पातु प्रधानेशी पातु पादौ च पुष्पिणी आपादमस्तकं श्यामा पूर्वे रक्षतु पुष्टिदा उत्तरे पुरा रक्षे विद्या रक्षतु पश्चिमे विजया दक्षिणे पातु मेधा रक्षतु चानले प्राज्ञा रक्षतु नैऋत्यां वायव्यां शुभलक्षणा ईशान्यां देवी मातङ्गी शुभकारिणी ऊर्ध्वं पातु सदा देवी देवानां हितकारिणी पातले पातु मां नित्या वासुकी विश्वरूपिणि अकारादिक्षकारान्तमातृकारूपधारिणि आपादमस्तकम्पाया दष्टमातृस्वरूपिणि अवर्गसम्भवा ब्राह्मी मुखं रक्षतु सर्वदा कवर्गस्थातु माहेशी पातु दक्षभुजं तथा चवर्गस्थातु कौमारी पायान्मे वामकं भुजं दक्षपादं समाश्रित्य टवर्गं पातु वैष्णवी वर्गजन्मा वाराही पायान्मेवामपादकं तथा पवर्गजेन्द्राणि पार्शादीन् पातु सर्वदा यवर्गस्थातु चामुण्डा हृद्धोर्मूले च मे तथा हृदादिपाणिपादान्तजठगाननसञ्ज्ञिकं चण्डिका च शवर्गस्था रक्षतां मम सर्वदा विशुद्धं कण्ठमूलं तु रक्षतात् षोडशस्वराः हृदं भुजं मणिपूरं ढातिपान्तदशवर्णस्वरूपिणि स्वाधिष्ठानं तु षत्पत्रं वादिलान्तस्वरूपिणि वादिशान्तस्वरूपा व्यान्मोलाधारं चतुर्दलम् हं क्षार्णमाज्ञाद्विदलं भ्रुवोर्मध्यं सदावतु अकारादिक्षकारान्तमातृकाबीजरूपिणी मातङ्गी मां सदारक्षेदापादतलमस्तकम् इमं मन्त्रं समुद्धार्य धारयेद्वामके भुजे घण्टे वाद्धारयेद्यस्तु स वै देवो महेश्वरः तं दृष्ट्वा देवताः सर्वाः प्रणमन्ति सुदूरतः तस्य सम्यक् सम्यग्गन्तुं न शक्यते इन्द्रादीनां लभेत् सत्यं वोपतिर्वशगो भवेत् वाक्सिद्धिर्जायते तस्य अणिमाद्यष्ट सिद्धयः अज्ञात्वा कवचं देव्याः श्यामलां योजपेन्नरः तस्वश्यं सा दिवी योगिनी सदा यहाँ अतो दुखी भविष्य जन्मकोटि सदा मूको मंत्रिर्न विद्य गुरुपाद नमस्कृत यहां मंत्र भवतु तथा तु कवचं देव्याः सफलं गुरुसेवया इहलोकेन नृपो भूत्वा पठेन्मुक्तो भविष्यति बोधयेत्परशिष्याय दुर्जनाय सुरेश्वरी निन्दकाय कुशीलाय शक्तिहिंसापराय च यो ददाति न सिद्ध्येत मातङ्गीकवचं शुभम् न देयं सर्वदा भद्रे प्राणैः कण्ठगतैरपि गोप्यतरं गोप्यं गुह्याद् गुह्याद्गुह्यतमं महत् दद्याद्गु गुरुस्सुशिष्याय गुरुभक्तिपराय च शिवे नष्टे गुरुस्त्राता गुरो नष्टे न कश्चन इति श्रीशक्तितन्त्रमहार्णवे श्रीश्यामलाकवचं श्रीलिताम्बिकापरदेवतामस्तु నా ఈ ప్రయత్నం మీకు నచ్చినట్లయితే భక్తి అన్లిమిటెడ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి